अस्मद्देशीयाः ऋषयः पराशरः कल्माषपादः नाम राजा मृगार्थं कदाचित् अरण्यं गतवान् आसीत्। तत्र मार्गभ्रष्टः सः पर्वतमूलस्थे लघुमार्गे गच्छन् आसीत्। तावता वसिष्ठपुत्रः शाक्तिमहर्षिः तत्र आगतः। राजा तं सूचितवान् यत् मार्गात् अपसरतु इति। तदा मुनिः उक्तवान्, भवान् एव मार्गात् अपगत्य मम गमनार्थम् अवकाशं कल्पयतु इति। एतत् श्रुत्वा राजा क्रुद्धः। सः बाणेन मुनिं प्रहृतवान्। तदा कुपितः मुनिः, मनुष्यः अपि भवान् मनुष्यः इव व्यवहरन् पशुः इव व्यवहृतवान्। अतः भवान् तस्य जन्तोः रूपं प्राप्नोतु। यं जन्तुम् इतः परं भवान् ऐदम्प्राथं येन द्रक्ष्यति इति शापं दत्तवान्। तावता एव तेन मार्गेण गच्छन् कश्चन व्याघ्रः राज्ञा दृष्टः। अपरक्षणे एव राजा व्याघ्रः इव गर्जन् अग्रे आगत्य मुनिं मारितवान्, तं खादितवान् च। अनन्तरं सः राक्षसरूपं प्राप्य ततः कुत्रापि निर्गतवान्। शाक्तिमुनेः पत्नी अदृश्यन्ती तत्समये गर्भवती आसीत्। 12 वर्षाणि अतीतानि चेदपि तस्याः गर्भतः शिशुः न निर्गतः। तत्प्रदेशवासिनः मुनयः परस्परं वदन्ति स्म यत् अदृश्यन्त्याः गर्भे स्थितः शिशुः मन्त्रपठनं कुर्वन् भवति इति। अग्रे कदाचित् शिशुः उत्पन्नः। तस्य नाम निश्चितम् अभवत् पराशरः इति। कपिलपुलस्त्यादयः तम् अध्यापितवन्तः। पराशरः मातुः मुखात् श्रुतवान् यत् स्वपितरं मारितवान् जनः इदानीं राक्षसरूपेण अटति इति। अतः सः समस्तराक्षसानां संहारार्थं कञ्चित् यज्ञम् आरब्धवान्। एतत् श्रुत्वा वसिष्ठः अन्यैः मुनिभिः सह आगत्य पराशरं प्रार्थितवान् यत् भवता यज्ञः स्थगनीयः इति। पितामहस्य वचनम् अङ्गीकृतवान् पराशरः, किन्तु एतावता सः यज्ञकुण्डे अग्निं ज्वलितवान् आसीत्। तस्य निर्वापणं तु शास्त्रविरुद्धम्। अतः पराशरः यज्ञकुण्डतः अग्निम् उन्नीय हिमालयदिशि वेगेन क्षिप्तवान्। हिमालये तदा तदा अग्निः उत्पद्यते, अरण्यं भस्मसात् करोति च। एतद्दृष्ट्वा जनाः परस्परं वार्तालापं कुर्वन्ति यत् हिमस्य द्रवीकरणार्थं पराशरेण क्षिप्तः अग्निः एव एवं तदा तदा दृश्यते इति।